हरिः ॐ। आकृष्णेन रजसा वर्धमानो निवेशयन्नमृतं मर्द्यञ्च हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि। त्वां गन्धर्वा अखणौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि। अक्षन्नमी मदन्तैषवप्रिया अधूखत हस्तोखत स्वभानवो बिभ्रानविष्ठयामतीजोजान् विन्द्रते हरि अक्षतां समर्पयामि। नाभिर्मे चित्तं विज्ञानं वायुर्मे वचिर्भसत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं वसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा प्रतिष्ठितः। हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। ओषधीः प्रतिमो तद्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजिद्वरीर्विरुधः पारैष्वाः ऋतुकालोद्भव पुष्पाणि समर्पयामि। सायङ्काले नैवेद्यः।